नमस्कार शिव भक्तांना आज आपण भगवान शिव यांचा महामृत्युंजय मंत्र पाहणार आहोत तुमच्या मनामध्ये जर मृत्यूविषयी भीती वाटत असेल तुम्ही एखाद्या आजारानं जर ग्रसित असाल तुम्ही महा भगवान शिव यांचा हा महामंत्र ऐका जप करा तुमच्या मनातील भीती आणि मृत्यूबद्दलची भीती तुमची निघून जाईल तसेच तुम्ही मृत्यूवरती विजय प्राप्त करा ओम त्र्यंबकम यजामहे त्रिंबकम यजामहेर्धनम उरुवारुक्मिव <mile> वन्दनान् मृत्युर्मोक्षीयमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव बन्द मृत्युर्मोक्षीयममृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मिव बन्दनान् मृत्युर्मोक्षीयममृता यजामहे सुगन्धिं मृत्युमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिवनान् मृत्युर्मोक्षीयमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव वन्दनान् मृत्युर्मोक्षीयमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव बन्द मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मिव बन्दनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् अमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मिव वन्दनान् मृत्युर्मोक्षीयममृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव वन्दनान् मृत्युर्मोक्षीयमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव वन्दनान् मृत्युर्मोक्षीयमृता दुर् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मिव वन्दनान् मृत्युर्मोक्षीयममृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव वन्दनान् मृत्युर्मोक्षीयममृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुवारुक्मिव वन्दनान् मृत्युर्मोक्षीयममृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्दनान् मृत्युर्मोक्षी यमममृता